पुरत्सहस्रारशिखातितीव्रम् सुदर्शनम् भास्करकोटितुल्यम् सुरद्विषाम् प्राणविनाशि विष्णोः चक्रम् सदाहम् शरणम् प्रपद्ये विष्णोर्मुकोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रम् शङ्खं सदाहं शरणं प्रपद्ये किरन्मयीम् मे रुसमानसाराम् कौमोदकीम् दैत्यकुलैकहन्त्रीम् वैकुण्ठवामाग्रकराभिमृष्टाम् गदाम् सदाहं शरणं प्रपद्ये रक्षोऽसुरानाम् कठिनोऽग्रकण्ठच्चेदक्षर तम् नन्दकम् नाम हरेः प्रदीप्तम् खड्गम् सदाहम् शरणं प्रपद्ये यज्ञानिनादश्रवणात्सुराणाम् चेतांसि सद्यः भवन्ति दैत्याशिनिबानवर्षी शाङ्गम् सदाहम् शरणम् प्रपद्ये इमम् हरेः पञ्चमहायुधानाम् स्तवम् पठेत्योऽनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा मनाकुलात्मा सुखी भवेत्तत्कृत सर्वरक्षः सशङ्खचक्रं स गदासिशाङ्गम् पीताम्बरं कौत्सुभवत्स चिह्नम् श्रिया समेतोज्ज्वलशोभिताङ्गम् विष्णुम् सदाहं शरणम् प्रपद्ये जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्याम् नारसिंहश्च सर्वतः पातु केशवः इति श्रीपरमहंस परिव्राजकाचार्य श्रीमच्छङ्कराचार्य विरचितम् सम्पूर्णम्